ఇక్కడ పాటు జోష్ భజనలు చెప్తాయి కదా ఆయన భజనలు 4 భజనలు లక్ష్మీ జయ గురుదత్త. ఈ ప్రదోష సమయాన స్వాముల వారి సమక్షంలో మనం ఇంతమందిని కలిసి శివానంద లహరి ముందుగా ఆరంభించబోతున్నాం. మనం నేర్చుకున్న విధాన శృతి శుద్ధంగా స్వామివారు తమ సమయాన్ని, అమూల్యమైన సమయాన్ని మన కోసం కేటాయించడం వల్ల వారి చెవులకి ఎటువంటి అపస్వరము హడావిడి లేకుండా నిదానంగా అందరూ ఒకే విధాన చదువుకుంటూ వెళ్తే వారిలోనే శివశక్తుల్ని దర్శనం చేసుకోవచ్చు. ఇటువంటి అవకాశము మళ్ళీ మళ్ళీ రావడం కష్టం కాబట్టి చాలా స్పష్టంగా ఉచ్చారణ దోషం లేకుండా చాలా బాగా చదవాలని కోరుతున్నాను. స్వామివారి పాదపద్మాలకు అనేక నమస్కారాలు చేస్తూ శివానంద లహరిని ప్రారంభం చేద్దాం. ఈ మైకులో వచ్చే విధానాన్ని గమనించుకుంటూ మీరందరూ చక్కగా చదువుకుంటూ వెళ్ళాలి. పొద్దున్న మనం భగవద్గీతను చూసాము. ఒక విధానంగా పద్ధతిగా ఎలా వెళ్ళిందో అలాగా స్వామివారు ఇప్పుడు అలా సంతోషించాలి, మీది కూడా ఎంతో బాగుందమ్మా అని. ఆ విధంగా మనం అందరం కూడా ఒకే గళంగా ఏర్పడి చక్కగా చదవాలని కోరుకుంటున్నాను. జై గురుదత్త. కళాభ్యాం చూడాలంకృత శశి కళాభ్యాం నిజతప కళాభ్యాం భక్తేషు ప్రకటిత ఫలాభ్యాం భవతు మే శివాభ్యాం అస్తోక త్రిభువన శివాభ్యాం హృది పునర్భవాభ్యాం ఆనంద స్ఫురదనుభవాభ్యాం నతిరియం గడంతి శంభో త్వచ్చరిత సరిత కిల్బిషరజో దళంతి ధీకుల్యాసరణిషు పతంతి విజయతాం విశంతి సంసార భ్రమణ పరితాపోపశమనం వసంతి మచ్చేతో హృదమువి శివానంద లహరి త్రైవేద్యం హృద్యం త్రిపురహర మార్గ్యం త్రినయనం జటాభారోదారం చలదురగహారం మృగధరం మహాదేవం దేవం మయి సదయ భావం పశుపతిం చిరాలంబం సాంబం శివమతి విడంబం హృది భజే సహస్రం వర్తంతే జగతి విబుధా క్షుద్ర ఫలదా న మన్యే స్వప్నే వా తదనుసరణం తత్కృత ఫలం హరి బ్రహ్మాదీనామపి నికటభాజామ సులభం చిరం యాచే శంభో శివ తవ పదాంభోజ భజనం స్మృతౌ శాస్త్రే వైద్యే శకున కవితా గాన పణితౌ పురాణే మంత్రే వా స్తుతి నటన హాస్యేష చతురః కథం రాజ్ఞాం ప్రీతిర్భవతి మయి కోహం పశుపతే పశున్మాం
सर्वज्ञ प्रहित कृपया पालय विभो। घटो वा मृत्पिण्डो व्यणुरपि च धूमोऽग्निरचलः पटो वा तन्तुर्वा परिहरति किं घोरशमनं। वृथा कण्ठक्षोभं वहसि तरसा तत्कवचसा पदाम्भोजं शम्भोर्भज परमसौख्यं व्रजसुधी। मनस्ते पादाब्जे निवसतु वचस्तोत्रपणितौ करश्चाभ्यर्चायां श्रुतिरपि तथा कर्णनविधौ। तव ध्याने बुद्धिर्नयनयुगलं मूर्तिविभवे परग्रन्थात्रैर्वा परमशिवजाने परमतः। यदा बुद्धिस्सुप्तौ रजतमिति काचास्मनिमणिर्जले कैष्टे क्षीरं भवति मृगतृष्णासु सलिलम्। तदा देवभ्रान्त्या भजति भवदन्यं जडजनो। महादेवेशं त्वां मनसि च नमत्वा पशुपते। गभीरे कासारे विशति विजने घोरविपिने। विशाले शैले च भ्रमति कुसुमार्धं जडमतिः। समर्प्यैकं चेतः सरसिजमुहानाद भवते। सुखेनावस्थातुं जन इह न जानाति किमहो। नरत्वं देवत्वं नरवनमृगत्वं मशकता। पशुत्वं कीटत्वं भवतु विहगत्वादिजननं। सदा त्वत्पादाब्ज स्मरण परमानन्दलहरी। विहारासक्तं चेदयमिह किमुक्तेन वपुषा। वटुर्वा गेही वा यतिरपि जटी वा दरिद्रो। नरो वा यः कश्चित् भवतु भव किं तेन भवति। यदीयं हृत्पद्मं यदि भवदधीनं पशुपते। तदीयस्त्वं शम्भो भवसि भवभारं च भवसि। गुहायां गेहे वा बहिरपि वने वा त्रिशिखरे। जले वा वह्नौ वा वसतु वसते किं वद फलम्। सदा यस्यैवान्तःकरणमपि शम्भो तव पदे। स्थितं चेद्योगोऽसौ स च परमयोगी स च सुखी। असारे संसारे निज भजन दूरे जडति या। भ्रमन्तं मामन्दं परमकृपया पातुमुचितं। मदन्यको दीनस्तव कृपण रक्षाति निपुणः। त्वदन्य
सुपते प्रभुस्त्वं दीनानां खलु परमबन्धुः पशुपते प्रमुख्योऽहं तेषामपि किमुतबन्धुत्वमनयो त्वयैव क्षन्तव्या शिवमदपराधाश्च सकला प्रयत्ना कर्तव्यं मदवनमियं बन्धुसरणी उपेक्षा नो चेत् किं न हरसि भवद्ध्यानविमुखा दुरासा भूयिष्ठा विधिलिपिमसक्तो यदि भवान् शिरस्तद्वैरात्रं न खलु सुवृत्तं पशुपते कथं वा निर्यत्नं करनखमुखेनैव लुलितम् विरिञ्चित् दीर्घायुर्भवतु भवता तत्परशिरः चतुष्कं संरक्ष्यं स खलु भुवि दैन्यं लिखितवान् विचारः को वा मां विशदकृपया पाहि शिवते कटाक्षव्यापारः स्वयमपि च दीनावनपरः फलात्वा पुण्यानां मयि करुणया वा त्वयि विभो प्रसन्नेऽपि स्वामिन् भवदमलपादाब्जयुगलं कथं पश्येयं मां स्थगयति नमः सम्भ्रमजुषा निलिम्पानां श्रेणिर्निजकनकमाणिक्यमकुटैः त्वमेको लोकानां परमफलदो दिव्यपदवीं वहन्तस्त्वन्मूलां पुनरपि भजन्ते हरिमुखा कियद्वा दाक्षिण्यं तव शिवमदासा च कियती कदा वा मद्रक्षां वहसि करुणापूरितदृशा दुरासा भूयिष्ठे दुरधिपगृहद्वारघटके दुरन्ते संसारे दुरितनिलये दुःखजनके मरायासं किं न व्यपनयसि कस्योपकृतये वरेयं प्रीतिश्चेत् तव शिव कृतार्था खलु वयम् धृता मोहाटव्यां चरति युवतीनां कुचगिरौ नटस्त्यासा सागा झटति झटिति स्वैरमभितः कपालिं भिक्षो मे हृदयकपिमत्यन्तचपलम् दृढं भक्त्या बद्ध्वा शिव भवदहीनं कुरु विभो धृतिस्तम्भाधारां दृढगुणनिबद्धां सगमनां विचित्रां पद्माढ्यां प्रतिदिवस सन्मार्गघटिकां स्मरारे मच्चेतः स्फुटपटकुटीं प्राप्य विशदा जय स्वामिन् शक्त्या सह शिवगणैः सेवित विभो प्रलोभाद्यैः
सुखदो मे भव विभो विधित्वं विष्णुत्वं दिशसि खलु तस्या फलमिति पुनश्च त्वां द्रष्टुं दिवि भुवि वहन् पक्षिमृगतान् अदृष्ट्वा तत्खेदं कथमिह सहे शङ्कर विभो कदा वा कैलासे कनकमणिसौधे सह गणैः वसन् शम्भोरग्रे स्फुटघटितमूर्धाञ्जलिपुटः विभो साम्ब स्वामिन् परमशिव पाहीति निगदन् विधातॄणां कल्पान् क्षणमिव विनेष्यामि सुखतः कवै ब्रह्मादीनां जय जय वचोभिर्नियमिनां गणानां केळीभिर्मदकलमहोक्षस्य ककुदि स्थितं नीलग्रीवं त्रिनयनमुमाश्लिष्टवपुषं करात्वां पश्येयं करधृतभृगं खण्डपरशुं कदा वा त्वां दृष्ट्वा गिरिशतव भव्याग्रियुगलं गृहीत्वा हस्ताभ्यां शिरसि नयने पक्षशिवहं समाशिष्याभ्राय स्फुटजलजगन्धान् परिमलान् अलभ्यां ब्रह्माद्यै मुदमनुभविष्यामि हृदये करस्ते हेमाद्रौ गिरिशनिकटस्थे धनपतौ गृहस्थे स्वद्भुजामर सुरभिचिन्तामणिगणे शिरस्थे सीतांशौ चरणयुगलस्थे किल शुभे कमर्थं दास्येऽहं भवतु भवभद्रं मम मनः सारूप्यं तव पूजने शिवमहादेवेति संकीर्तने सामीप्यं शिवभक्तिदुर्यजनता सागत्य सम्भाषणे सालोक्यं च चराचरात्मकतनुं ज्ञाने भवानीपते सायुज्यं मम सिद्धमत्र भवति स्वामिन् कृतार्थोऽस्म्यहम् त्वत्पादाम्बुजमर्चयामि परमं त्वां चिन्तयाम्यन्वहम् त्वामीशं शरणं व्रजामि वचसा त्वामेव याचे विभो ईशां मेहि सचाक्षुषीं सगरुणां दिव्यैश्चिरं प्रार्थितां शम्भो लोकगुरो मदीयमनसा सौख्योपदेशं कुरु वस्त्रोद्धूतविधौ सहस्रकरता पुष्पार्चने विष्णुता गन्धे गन्धवहात्मताम्रपचने बहिर्मुखाध्यक्षता पात्रे काञ्चन गर्भतास्ति मयि चेत् पायेन्दुचूडामणे शुश्रूषां करवाणि ते पशुपते स्वामिन् त्रिलोकी गुरो नालं वा परमोपकारकमिदं त्वेहं पशूनां पते पश्यन् कुक्षिगतान्
गणान् बाह्यस्थितान् रक्षितुं सर्वामर्त्यपलायनौषधमतिं ज्वालाकरं भीकरं निक्षिप्तं गरलं गणे अगिलितं नोकीनमेव त्वया ज्वालोग्रस्सकलामरादिभयदक्षेणं कथं वा त्वया दृष्टं किञ्च करे धृतः करतले किं पक्वजम्बूफलम् जिह्वायां निहितश्च सिद्धगुणिका वा कण्ठदेशे हृतः किं ते नीलमणिर्विभूषणमयं शम्भो महात्मन्वद नालं वा सहृदेव देव भवतस्येवानुतिः पूजा वा स्मरणं कथा श्रवणमप्यालोकनं मादृशाम् स्वामिन्नस्थिरदेवतानुसरणायासेन किं लभ्यते का वा मुक्तिरितः कुतो भवति चेत् किं प्रार्थनीयं तदा किं ब्रुवस्तव साहसं पशुपते कस्यास्ति शम्भो भव धैर्यं चेदृशमात्मनस्थितिरियं चान्यै कथं लभ्यते ध्रस्यद्देवगणं त्रसन्मुनिगणं नश्यत् प्रपञ्चं लयं पश्यन् निर्भय एक एव विहरत्यानन्दसान्द्रो भवान् योगक्षेमदुरन्धरस्य सकलश्रेयप्रदोद्योगिनो दृष्टादृष्टमतोपदेशकृतिनो बाह्यान्तरव्यापिनः सर्वज्ञस्य दयाकरस्य भवतः किं वेदितव्यं मया शम्भो लो परमानरङ्ग इति मे चित्ते स्मराम्यन्वहम् भक्तो भक्तिगुणावृते मुदमृता पूर्णे प्रसन्ने मनः कुम्भे साम्बतवाङ्घ्रिपल्लवयुगं संस्थाप्य संवित्फलम् सत्त्वं मन्त्रमुदीरयन् निजशरीरागारशुद्धिं वहन् पुण्याहं प्रकटीकरोमि रुचिरं कल्याणमापादयन् आम्नायाम्बुधिमादरेण सुमनः सङ्गासमुद्यन्मनो मन्थानं दृढभक्तिरज्जुसहितं कृत्वा मदित्वा ततः सोमं कल्पतरुं सुपर्वसुरभिं चिन्तामणिं धीमता नित्यानन्दसुधा निरन्तररमा सौभाग्यमातन्वते प्रापुण्याचलमार्गदर्शितसुधा मूर्तिप्रसन्नः शिवः सोमः सत्कर्णसेवितो मृगधर पूर्णस्तमो मोचकः चेतः पुष्करलक्षितो भवति चेदानन्दपादोनिधिः प्रागल्भ्येन विजृम्भते सुमनसा वृत्तिस्तदा जायते धर्मो मे चतुरङ्घ्रिकः सुचरितः पापं विनाशं कामक्रोधमदादयो विगलिता कालासुखाविष्कृतः ज्ञानानन्दमहौषधिः सुफलिता कैवल्यनादे सदा मान्ये मानसपुण्डरीकनगरे राजा
पीताम्बोरासि दिव्यामृतैः हृत्केदारयुताश्च भक्तिकलमा साफल्यमातन्वते दुर्भिक्षान् मम सेवकस्य भगवन् विश्वेश भीतिः कुतः पापोत्पातविमोचनाय रुचिरैश्वर्याय मृत्युञ्जय स्तोत्रध्याननति प्रदक्षिण सपर्यालोकनाकर्णने जिह्वा चित्तशिरोङ्घ्रिहस्तनयन श्रोत्रैरहं प्राभितो मामाज्ञापय तन्निरूपय मुहुर्मामेव मामेव च गाम्भीर्यं परिकापदं गणधृति प्राकारमुच्यद्गुणस्तोमश्चान्तबलं घनेन्द्रियचयो वाराणि देहस्थितः विद्यावस्तु समृद्धिरित्यखिल सामग्री समेते सदा दुर्गातिप्रियदेव मामकमनो दुर्गे निवासं कुरु मागच्छस्त्वमितस्ततो गिरिशवो मय्येव वासं कुरु स्वामिन् आदिकिरातमामगमन कान्तारसीमान्तरे वर्तन्ते बहुशो मृगामदजुषो मात्सर्यमोहादयः तान् हत्वा मृगया विनोदरुचिता लाभं च सम्प्राप्स्यसि कररत्नमृगकरीन्द्रभङ्गो घनसार्दूलविखण्डनोऽस्तजन्तुः गिरिशो विशदाकृतिश्च चेतः वरे पञ्चमुखोऽस्ति मे कुतोऽभिः छन्दस्याभिशिखान्वितैर्द्विजवनैः संसेविते शाश्वते सौख्यापादिनिखेदभेदिनि सुधासारै फलैर्दीपिते चेतः पक्षिशिखामणे त्यज वृथा सञ्चारमन्यैरलम् नित्यं शङ्करपादपद्मयुगळी दीने विहारं कुरु आकीर्णेन कराजिकान्तिविभवैरुद्यत्सुधा वैभवैः आदौ तेऽपि च पद्मरागललिते हंसव्रजैराश्रिते नित्यं भक्तिमधुगणैश्च रहसि स्वेच्छाविहारं कुरु स्थित्वा मानसराजहंसगिरिजानादाग्रिसौधान्तरे विभूत्यानवसन्तसङ्गिनि रामेघजीर्णच्छदा स्रस्ता भक्तिलताच्छटा विलसिता पुण्यप्रवाळश्रिताः दीप्यन्ते गुणकोरकाब्जपवच पुष्पाश्च सत्त्वासनाः ज्ञानानन्दसुधामरन्दलहरी संवित्फलाभ्युन्नतिः नित्यानन्दरसालयं सुरमुनि स्वान्ताम्बुजाताश्रयं सत्यं सत्त्विजसेवितं कलुषहृत् सद्वासनाविष्कृतं जम्बुद्यानसरोवरं व्रजमनोहंसावतं सस्थिरं किं क्षुद्राश्रयपल्वलभ्रमणसञ्जातश्रमं प्राप्स्यसि आनन्दामृतपूरिता हरपदाम्बोजालपानोद्यता
लतिका शाखोपशाखान्विता उच्चैर्माससकायमानपटली आक्रम्य निष्कल्मष नित्याभीष्टफलप्रदा भवतु मे सत्कर्म संवर्धिता सन्ध्यारम्भविजृम्भितं श्रुतिशिरस्थानान्तराधिष्ठितं सप्रेम भ्रमराभिराममसकृत् सद्वासनाशोभितं भोगीन्द्राभरणं समस्तसुमनं पूज्यगुणाविष्कृतं सेवे श्रीगिरिमल्लिकार्जुनमहालिङ्गं शिवालिङ्गितं बृह्यीचारटनोत्कटः करिमदग्राही स्फुरन्माधवालादो नादयुतो महासितवपु पञ्चेषु नाचाधृतः सत्पक्षः सुमनो वनेषु सपुनः साक्षान्मदीये मनो राजीवे भ्रमराधिपो विहरतां श्रीशैलवासी विभुः कारुण्यामृतवर्षिणं घनविपद्ग्रीष्मच्छिदाकर्मठं विद्यासस्य फलोदयाय सुमनः संसेव्यमिच्छाकृतिम् नृत्यद्भक्तमयूरमद्रिनिलयं चञ्चज्जटामण्डलं शम्भो वाञ्छति नीलकण्ठरसदा त्वां मे मनश्चातकः आकाशे रसिकी समस्तफणिनां नेत्राकलापीनतानुग्राहि प्रणवोपदेशनिनदै केलीयोगीयते श्यामां शैलसमुद्भवां घनरुचिं दृष्ट्वा नटन्तं मुदा वेदान्तोपवने विहाररसिकं तं नीलकण्ठं भजे सन्ध्याकर्मदिनात्ययो हरिकराघात प्रभूतानकत्वानो वारिदगर्जितं द्विविशदां दृष्टिच्छटा चञ्चला भक्तानां परितोषबाष्पवितते वृष्टिर्मयूरी शिवा यस्मिन्नुज्ज्वलताण्डवं विजयते तं नीलकण्ठं भजे आद्यायामि तेजसे श्रुतिमलैर्वेद्याय साध्यायते विद्यानन्दमयात्मने जगत संरक्षणोद्योगिने ध्येयाय किल योगिभिः सुरगणैर्ययाय मायाविने सम्यक् ताण्डव सम्भ्रमाय जगिने सेयं नतिस्सम्भवे नित्याय त्रिगुणात्मने पुरजिते कात्यायनी श्रेयसे सत्यायाधिकुटुम्बिने मुनिमन प्रत्यक्ष चिन्मूर्तये माया सृष्टजगत्त्रयाय सकलानायासञ्चारिणे सायं ताण्डव सम्भ्रमाय जडिने सेयं नतिस्सम्भवे नित्यं सोदरपोषणाय सकलानुद्दिश्य वित्ताशय व्यर्थं पर्यटनं करोमि भवतः सेवां न जाने विभो मज्जन्मान्तरपुण्यपाकबलतः त्वं सर्वसर्वान्तरः तिष्ठस्येव हि तेन वा पशुपते ते रक्षणीयोऽस्म्यहम् एको वारिजबान्धवक्षिणो व्याप्तं तमो मण्डलं धित्वा लोचनगोचरोऽपि भवति त्वं कोटिसूर्यप्रभः वेद्यं किं न भवस्य हो घनतरं ईदृग्भवेन्मत्तमः तत्सर्वं व्यपनीय मे पशुपते साक्षात् प्रसन्नो भव हंसः पद्मवनं स
समिच्छति यथा नीलाम्बुदं चातकः कोकः कोकनदः प्रियं प्रतिदिनं चन्द्रं चकोरस्तथा चेतो वाञ्छति मामकं पशुपते चिन्मार्गमृग्यं विभो गौरीनाथ भगवत्पदाब्जयुगलं कैवल्यसौख्यप्रदम् रोधस्थो यहृतश्रमेण पथिकश्चायातरो वृष्टितो भीतस्वस्थगृहं गृहस्थमतिर्दीनं धार्मिकम् दीपं सन्तमसाकुलश्च शिखिनं सीतावृतस्त्वं तथा चेतः सर्वभयावहं व्रजसुखं शम्भोरमम्भोरुहम् अङ्कोलं निजबीजसन्ततिरयस्कान्तोपलं सूचिका साध्वीनैजविभुं लताक्षितिरुहं सिन्धुः सरिद्वल्लभम् प्राप्नोति यदा तदा पशुपते पादारविन्दद्वयं चेतो वृत्तिरूपेत्य तिष्ठति सदा सा भक्तिरित्युच्यते आनन्दासुधिरा तनोति पुलकं नैर्मल्यतश्चादनं वाचा शङ्खमुखस्थितैश्च जठरा पूर्तिं चरित्रामृतैः रुद्राक्षैर्भसितेन देववपुषो रक्षां भवद्भावना पर्यङ्के विनिवेश्य भक्तिजननी भक्ताद्भकं रक्षति मातावर्तितपादुका पशुपते रङ्गस्य कूर्चायते गण्डूशाम्बुनिषेचनं पुररिपो दिव्याभिषेकायते किञ्चित् भक्षितमांसशेषकबलं नव्योपहारायते भक्ति किं न करोत्यहो वनचरो भक्तावतंसायते वक्षस्थाडनमन्तकस्य कठिनापस्मारसंवर्धनं भूभृत्पर्यटनं नमत्सुरशिर ओणीरसङ्घर्षणम् कर्मेदं मृदुलस्य तावकपदद्वन्द्वस्य गौरीपते मच्चेतो मणिपादुका विहरणं शम्भो शरणाङ्गीकुरु वक्षस्थाडनशङ्कया विचलितो वैवस्वतो निर्जराः कोटिरोज्ज्वलरत्नदीपकलिका नीराजनं कुर्वते दृष्ट्वा भक्तिवधूस्तनोति निभृता श्लेषं भवानीपते यच्चेतस्तव पादपद्मभजनं तस्येह किं दुर्लभम् क्रीडार्थं सृजसि प्रपञ्चमखिलं क्रीडामृगास्ते जना यत्कर्माचरितं मया च भवतः प्रीत्यै भवत्येव तत् शम्भो स्वस्य कुतूहलस्य करणं मच्चेष्टितं निश्चितं तस्मात् मामकरक्षणं पशुपते कर्तव्यमेव त्वया बहुविधपरितोषभाष्पूर स्फुटकुलकाङ्कितचारुभोगभूमिं चिरपदफलकाङ्क्षि सेव्यमाना परमसदाशिवभावना प्रपद्ये अमितमुदमृतं मुहूर्तुहन्तीं विमलभवत्पदकोष्ठमावसन्ती सदय पशुपते सुपुण्यपाका मम परिपालय भक्तिधेनुमेका जडता पशुता कलङ्किता कुटिलचरत्वं च नास्ति मयि देव अस्ति यदि राजमौले भवदाभर
नास्मि किं पात्रम् अर्हसि रहसि स्वतन्त्रबुद्ध्या हरिवसितुं सुलभ प्रसन्नमूर्तिः अगणितफलदायक प्रभुर्मे जररधिको हृदि राजशेखरोऽस्ति आरूढभक्तिभुनकुञ्चितभावचाप युक्तैः शिवस्मरणबाणगणैरमोघैः निर्जित्य किल्बिषरिपूर्विजयी सुधीन्द्रः सानन्दमावहति सुस्थिरराज्यलक्ष्मी ज्ञानाञ्जनेन समवेक्ष्य तमप्रदेशम् भित्त्वा महाबलिभिरीश्वर नाममन्त्रैः दिव्याश्रितं भुजगभूषणमुद्वहन्ति ये पादपद्मविहते शिवते कृतार्थाः भूगारतामुदवहद्यरपेक्षया श्रीभूगारयेव किमत सुमते लभस्व केदारमाकलितमुक्तिमहौषधीनां पादारविन्दभजनं परमेश्वरस्य आशापाशक्लेश दुर्वासनादि खेदोद्युक्तैर्दिव्यगन्धैरमन्त्रैः आशासाडीकस्य पादारविन्दम् चेतपेटीं वासितां मे तनोतु कल्याणिनं सरसचित्रगतिं सवेगम् सर्वे हितज्ञमनघं ध्रुवलक्षणाढ्यम् चेतस्तुरङ्गमधिरुह्य चरस्वरारे नेतः समस्तजगतां वृषभारूढ भक्तिर्महेशपदपुष्करमावसन्ति कालं विनीव कुरुते परितोषवर्षम् सम्पूरितो भवति यस्य मनस्तटाः तज्जन्म सस्यमखिलं सफलं च नान्यत् स्थिरा भवितुमीश्वरपादपद्मा सक्तावधूर्विरहिणीव सदा स्मरन्ति सद्भावना स्मरणदर्शनकीर्तनादि सम्मोहितेव शिवमन्त्रजपेन विन्दे सदुपचारविधिष्वनुबोधितां सविनयां सुहृदं समुपाश्रितां मम समुत्तरबुद्धिमिमां प्रभो वरगुणेन नवोढवधूमिव नित्यं योगिमनः सरोजदलसञ्चारक्षमस्त्वक्रमः शम्भो तेन कथं कठोरयमराड्वक्षकवाटक्षतिः अत्यन्तं मृदुलं पदङ्घ्रियुगलं हावे मनश्चिन्तय त्वेतल्लोचनगोचरं कुरु विभो हस्तेन संवाहये केशजनिं मनोस्य कठिनं तस्मिन् नटालीति मद्रक्षायै गिरिसीर्ति कोमलकरन्यासः पुराभ्यासितः नो चेद्दिव्यगृहान्तरेषु सुमनस्तल्पेषु वेद्यादिषु प्रायत्सत्सु शिलातलेषु नटनं शम्भो किमर्थं तव कञ्चित्कालमुमामहेश भवतं पादारविन्दार्चनैः कञ्चित् ध्यानसमाधिभिश्च नदिभिः कञ्चित् कथाकर्णनैः कञ्चित् कञ्चिदवेक्षणैश्च नुतिभिः
कञ्चिद्गजामीदृशीं यः प्राप्नोति मुदा त्वदर्पितमना जीवन् स मुक्तः खलु बाणत्वं वृषभत्वमर्धमपुषा भार्यात्वमार्यापते मोहित्वं सखिता मृदङ्गवहता चेत्यादिरूपं दधौ त्वत्पादे नयनार्पणं च कृतवान् त्वद्देहभावो हरिः पूज्यात् पूज्यतरः स एव हि न चेत् को वा तदन्योऽधिकः जननमृदियतानां सेवया देवतानां न भवति सुखलेश संशयो नास्ति तत्र अजनिममृतरूपं साम्बमीशं भजन्ते यैह सर्वसौख्यं ते धन्या लभन्ते तव परिचर्या संविधानाय गौर्या भव मम गुणधुर्यां बुद्धिकन्यां प्रदास्ये सकलभुवनबन्धो सच्चिदानन्दसिन्धो सदय हृदय गेहे सर्वदा संवसत्वम् जलधि मदन दक्षो नैव पातालभेदी न च वनमृगयायां नैव लुप्तप्रवीणः असनकुसुमभूषा वस्त्रमुख्यां सपर्या कथय कथमहन्ते कल्पयानीन्दुमौले पूजा द्रव्यसमृद्धयो विरचिता पूजा कथं कुर्महे पक्षित्वं न च वाकिटित्वमपि न प्राप्तं मया दुर्लभम् जाने मस्तकमङ्घ्रिपल्लवमुमा जानेन तेऽहं विभो न ज्ञातं हि पितामहेन हरिणा तत्त्वेन तद्रूपिणा आसनं करणं फणीकलापो वसनं चर्म च वाहनं महोक्षः मम दास्यसि किमस्ति शम्भो तव पादाम्बुजभक्तिमेव देहि यदा कृताम्भो निधिसेतुबन्धनः करस्थलाध कृतपर्वताधिपः भवानि ते लङ्घितपद्मसम्भवः तदा शिवार्चास्तव भावनक्षमः नतिभिर्नुतिभिस्त्वमीश पूजा विधिभिर्ध्यानसमाधिभिर्न तुष्टः धनुषा मुसलेन चास्मभिर्वा वदते प्रीतिकरं तथा करोमि वचसा चरितं वदामि शम्भो अहमुद्योगविधासु ते प्रसक्तः मनसा कृतिमीश्वरस्य सेवे शिरसा चैव सदा शिवं नमामि आद्या विद्या हृद्गता निर्गतासि विद्या हृद्या हृद्गता त्वत्प्रसादात् सेवे नित्यं श्रीकरं त्वत्पदाब्जम् भावे मुक्ते भाजनं राजमौले दूरीकृतानि दुरितानि दुरक्षराणि दौर्भाग्यदुःखदुरहङ्कृति दुर्वचांसि सारं तदीयचरितं वितरां पिबन्तं गौरी समाविह समुद्रसत्कटाक्षै सोमकलाधरमौलौ कोमलघनकन्धरे महामहसि स्वामिनि
निरन्तरं रमताम् सारसनाते नयने तावेव करौ स एव कृतकृत्यः यायेयौ यो भर्गं वदति क्षेते सदा च तत्स्मरति अतिमृदुलौ मम चरणावति कठिनं ते मनो भवानीश इति विचिकित्सां सन्त्यज शिव कथमासीद्धिरौ तदा प्रवेशः धैर्याकुशेन निभृतं रभसादाकृष्य भक्तिशृङ्खलया पुरहर चरणालये हृदयमदेभं वधानचित्यन्त्रैः प्रचरत्यभितः प्रगल्भवृद्ध्या मदमायेष मनः करीगरीयान् परिगृह्य नयेन भक्तिरज्वा परमस्थाणुपदं दृढं नयामुम् सर्वालङ्कारयुक्तां सरलपदयुक्तां साधुवृत्तां सुवर्णां सद्भिः संस्तूयमानां सरसगुणयुतां लक्षितां लक्षणाढ्याम् उद्यद्भूषा विशेषामुपगतविनयां योगमानाथरेखां कल्याणीं देव गौरीप्रिय मम कविता कन्यकां त्वं गृहाण इदन्ते युक्तं वा परमशिवकारुण्यजलधे गतौ तिर्यग्रूपं तव पदशिरोदर्शनधिया हरिब्रह्माणौ तौ दिवि भुवि चरन्तौ श्रमयुतौ कथं शम्भो स्वामिन् कथय मम वेद्योऽसि पुरतः स्तोत्रेणालनः प्रवच्मिनमृषा देवा विरिञ्चादयः स्तुत्यानां गणना प्रसङ्गसमये त्वामग्रगण्यं विदुः मा